శ్రీ లక్ష్మీ లక్ష్మీ యొక్క కవచాన్ని నమ్మికతో భక్తితో పఠిస్తే దుష్ట శక్తుల నుండి రక్షణ పొందుతారు ఈ కవచాన్ని పఠించడం ద్వారా భయాలను తొలగించి ధైర్యం కలుగుతుంది అంతేకాకుండా ఈ స్తోత్రం పఠించడం వల్ల శారీరక మానసిక ఆరోగ్యం మెరుగుపడుతుంది కష్ట నివారణ ఈ స్తోత్రం మనం ఏదైనా కష్టంలో ఉన్నప్పుడు భక్తితో పఠించి చూడండి కష్టం దూరం అవుతుంది అలాగే స్వామి కవచాన్ని నిత్యం పారాయణం చేస్తూ ఉంటే ధనాభివృద్ధి సంపద కలుగుతాయి అతిశీఘ్రంగా స్వామి అనుగ్రహం పొందాలంటే భక్తితో ఈ కవచాన్ని పఠించండి అనుభవం మీకే తెలుస్తుంది ఓం శ్రీ లక్ష్మీ నరసింహస్వామి నే నృసింహ కవచం प्रह्लादिनोदितम् पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनासनम् सर्वसम्पत्करम् चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विवृतास्यं विवृतास्यम् त्रिनयनम् शरदिन्दुसमप्रवम् लक्ष्म्यालिङ्गित वामाङ्गम् विभूदिभिरुपाश्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितम् तत्त पीतनिर्मलवासनं। सङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्तस्पुरन्मालिक्यदीप्तिभिः विराजितपदद्वन्द्वम् शङ्कचक्रातिहेतिभिः गरुत्माता सविनयम् स्तूयमानम् मुदान्वितम् सहृत्कमलसंवासम् कृत्वा तु कवचम् पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वकोऽपि स्तम्बवासः फालम् मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिन्मुनिवर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविध्याधिपः पातु नृसिंहो रसनाम् मम वक्त्रम् पात्विन्दुवदनः सदा प्रह्लादवन्दितः नृसिंह पातु मे कण्ठम् स्कन्दो भूबरणान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंह पातु मे भुजौ करौ मे देववरदो नृसिंह पातु सर्वतः हृदयम् योगि साध्यश्च निवासम् पातु मे हरिः मद्यम् पातु हिरण्यक्षा वक्षः कुक्षिविदारणः नाभिम् मे पातु नृहरिः स्वानाबी ब्रह्म संस्तुतः ब्रह्माण्डकोटयः कट्याम् यस्यासौ पातु मे कटिम् गुह्यम् मे पातु गुह्यानम् मन्त्राणम् गुह्यरूपदृक् ऊरुमनोभवः पातु जानुनी नररूपदृक् जङ्गे पातु दरा भारा हर्ता योऽसौ नृकेसरी सुरराजः प्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीषा पुरुषः पातु मे सर्वसस्तनु महोग्रः पूर्वतः पातु महावीराक्रजोऽतः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतो मुकः नृसिंहः पातु वायव्याम् सौम्यम् भूषणविग्रहः ईशान्यम् पातु बद्ध्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्योर्मृत्युर्न केसरी इदम् नृसिंहकवचम् प्रह्लादमुखमण्डितम् भक्तिमान्यः पटे नित्यम् सर्वपापैः प्रमुच्यते पुत्रवान् दनवान् लोके दीर्घायुरुपजायते यम् यम् कामयते कामम् तम् तम् प्रोप्नत्य संशयम् सर्वत्र जयमाप्नोति सर्वत्र भवेत् भूमन्त्यरिक्ष दिव्यानम् ग्रहणम् विनिवारणम् वृश्चिकोरगसम्भूता विशापहरणम् परम् ब्रह्म राक्षसयक्षाणम् दूरोत्सरणाकारकम् भूर्जेऽवतालपत्रे वा कवचम् लिखितम् शुभम् करमूले द्रुतम् येना सिद्धेयुः कर्म देवासुरमनुष्येषु स्वम् स्वमेव जयम् लभेत् एकः त्रिसन्ध्यं त्रिसन्ध्यम् वायः पटे नीयतो नरः सर्वमङ्गलमाङ्गल्यम् भुक्तिम् मुक्तिम् च विन्दति द्वात्रिशन्सहस्राणि पटे चुद्धात्मनम् ऋणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकम् विन्यसेद्यस्तु तस्य ग्रहभयम् हरेत् त्रिवारम् जपमानस्तु दत्तम् वार्याभिमन्त्रेय च प्रासयेद्यो नरो मन्त्रम् नृसिंहध्यानमाचरेत् तस्य रोगः प्रणस्यान्ति ये चास्युः कुक्षिसम्भवः इमित्र बहुनोक्तेन नृसिंहासदृशो भवेत् मनसा चिन्तितम् यत्तु स तच्चाप्नोत्य संशयम् गर्जन्तम् गर्जयन्तम् निजबुजपटलम् स्फोटयन्तम् हन्तम् म् तापयन्तम् दिवि भुविति दिचम् क्षेपयन्तम् क्षिपन्तम् रूप्यन्तम् तापयन्तम् दिवि भुविति दिचम् क्षेपयन्तम् क्षिपन्तम् क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् भरन्तम् क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् भरन्तम् వీక్ష్యం తం ఘూర్ణయం తం శరణికర నమామి వీక్ష్యం తం ఘూర్ణయం తం శరణికర శతే దివ్య నమామి ఇతి శ్రీ బ్రహ్మాండ పురాణే ప్రహ్లాదోక్తం శ్రీ నృసింహ కవచం సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి